ओम गणानां त्वा गणपतिं हवामहे कविं कवीनामुपवस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिविश्यै जसादनं प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्र्यवतु गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां विषये भवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। सदाशिवसमारम्भा शङ्कराचार्यमध्यमा अस्मदाचार्यपर्यन्तं वन्दे गुरुपरम्पराम्। ओम अथर्ववेदस्य पशुपोषणसूक्तम्। ओम एकैकयैषा सृष्ट्या सम्बभूव यत्र गा असृजन्तभूतकृतो विश्वरूपाः यत्र अभिजायते यमिन्या पर्तुः सा पशून् क्षीणातिर्फतिर्षाति ऐसा पशून् संक्षीणातिक्रव्यात् भूत्वा यद्वारे उदैनं ब्रह्मणे दद्यात् तथा स्योना शिवा स्यात्। शिवा भवपुरुषेभ्यो गोभ्यो अश्वेभ्यः शिवा। शिवा सर्वस्मै क्षेत्राय शिवा न इहैधि इह पुष्टिरिह रस इह सहस्रसातमा भव। पशून् यामिनी पोषया यत्र सुहार्दा सुकृतो मदन्ति विहाय रोगं तन्वा अश्वायाः तं लोकं यमिन्याभिसंभावो वसानो माहिंसीत् पुरुषान् पशूंश्च यत्र सुहार्दां सुकृतामग्न्यो त्रहुतां यत्र लोकः तं लोकं यमिन्याभिसंभावो वसानो माहिंसीत् पुरुषान् पशूंश्च। अथ अथर्ववेदस्य अभिः सूक्तम्। यद्राजानो विभजन्त इष्टापूर्तस्य षोडशं यमस्यामि सवासदाः अविष्टस्मान् प्रमुञ्चति दत्तस्येति भास्वता सर्वान् कामान् पूरयत्याभवन् प्रभवन् भवन् आकूतिप्रोभिदत्तस्येति पान्नोपादस्यति यो ददाति सितिपादमभिं लोके सम्मितं सनाकमभ्यारोहति यत्र शुल्को न क्रियते अबलेन बलीयसे पञ्चापूपं सितिपादमभिं लोके न सम्मितं प्रदातोपजीवति पितॄणाल्लोके क्षितं पञ्चापूपं सितिपादमभिं लोके न सम्मितं प्रदातोपजीवति सूर्यामाशयोरक्षितं इरेव नोपादस्यति समुद्र इव पयो महत् देवौ सवासिनाभिवसितिपान् नोपादस्यति क इदं कस्मा अदात् कामः कामायादात् कामो दाता कामः पतिगृहीता कामः समुद्रमाविवेश कामेन त्वा प्रतिगृह्णामि कामैतत्ते भूमिष्ट्वा प्रतिगृह्णात्वन्तरिक्षमिदं महत् माहं प्राणेन मात्मना मा प्रजया प्रतिगुष्य विरादिषि। हरि ओम।